अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम्। एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ली स्थिते भारतमण्डपम् इत्यत्र विश्व दूरसञ्चार मानकीकरण सभा इंडिया मोबाइल कांग्रेस इत्येतस्य कुर्यात् उद्घाटनम्। 90,100 अपि अधिकदेशानां नेतारः प्रौद्योगिकी विशेषज्ञाः भवेयुः सम्मिलिताः। कोलकाता नगरे अभया इत्येतस्यै न्यायं प्रापयितुं चिकित्सकानाम् अधिदेशम् एकता। अद्य आपत्सेवाः अतिरिच्य नैव प्रदास्यन्ति सेवाम् इति निर्णयः। IMA इत्येतस्य अपि अनुदिनम् उपवासः। शीर्षन्यायालये अद्य समाचरेत् महत्त्वपूर्णं वादश्रवणम्। बहराइच स्थलस्य पीडित परिवारम् अद्य मिलेत् मुख्यमंत्री योगी आदित्यनाथः। साम्प्रदायिक हिंसायाः अनन्तरं नगरे अनारतम् आरक्षिकर्मिणां दृष्टिः। तत्र स्थितिः सामान्या, तावत् अन्तर्जालसेवा साम्प्रतमपि पिनद्धा। वक्फ बिल इति विधेयके JPCT मन्त्रणायां कांग्रेस दलाध्यक्षं मल्लिकार्जुन खड़गे इत्यमुं विरुध्य वक्फ सम्पत्ति भ्रष्टाचारारोपः। अद्यापि आयोज्यमाने उपवेशने कोलाहल संभावना। अपि च विदेशवार्तायां राजनयिकगतिरोधवर्धनकारणेन केनडादेशस्य 6 राजनयिकाः भारतेन निष्कासिताः। केनडादेशेन तावत् स्वीय उच्चायुक्ताः अथ अन्ये अपि राजनयिकाः भारतात् समाहूताः। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ली स्थिते भारतमण्डपम् इत्यत्र विश्व दूरसञ्चार मानकीकरण सभाम् उद्घाटयेत्। एतत् वैश्विकम् आयोजनं 3,000 संख्याकान् दूरसञ्चार प्रविधि क्षेत्रे अग्रगण्यान् एकत्र आनयेत्, यत्र भारतम् आङ्किकीय सञ्चारस्य अथ प्रविधीनां भविष्यनिर्धारकत्वेन प्रमुखप्रतिभागित्वेन समक्षम् आगच्छेत्। एतत् तावत् प्रथमवारं जायमानम् अस्ति यत् ITU WTSA इत्यस्य आयोजनं भारते किं वा एशिया प्रशान्त क्षेत्रे क्रियमाणम् अस्ति। एषः अत्यन्तं महत्त्वपूर्णः वैश्विककार्यक्रमः अस्ति, यस्मिन् 90,100 प्रतिनिधयः देशेभ्यः 3,000 उद्योगजगतः नेतारः, नीतिनिर्मातारः अथ प्रविधिविशेषज्ञाः च सम्मिलिताः स्युः। एते खलु दूरसञ्चारस्य आङ्किकीय प्रविधेः अथ सूचनासञ्चार प्रविधिक्षेत्राणां प्रतिनिधित्वं कुर्युः। कोलकाता नगरे अभया इत्येतस्यै न्यायं प्रापयितुं चिकित्सकानाम् अधिदेशम् एकता दृश्यमाना अस्ति। चिकित्सकाः आपत्सेवाः अतिरिच्य अन्य स्वास्थ्यसेवाः नैव प्रदास्यन्ति इति तेषां कथनमस्ति। IMA इत्येतस्य अपि अनुदिनम् उपवासः प्रवर्धमानः अस्ति। एतस्मिन् महत्त्वपूर्णे प्रकरणे अद्य शीर्षन्यायालये वादश्रवणं भवेत्। बहराइच जनपदस्य हरदी क्षेत्रे रविवासरे दुर्गा प्रतिमायाः विसर्जनावधौ द्वयोः समुदाययोः विवादः जातः आसीत्। विवादस्य अनन्तरम् अद्य राज्यस्य मुख्यमन्त्री योगी आदित्यनाथः प्रातः 11:30 वादने पीडितपरिवारेण सह सम्मिलेत्। अवधातव्यं यत् एतस्याः घटनायाः अनन्तरं योगी प्रशासनं त्वरितं कार्याचरणम् अकरोत्। अथ समग्रे राज्ये उपद्रव कुर्वतां संरोधाय राज्ये सर्वत्र सुरक्षाबलानि व्यवस्थापयत्। एतावता अनेके उपद्रविणः निगडिताः सन्ति। अधुना च राज्ये स्थितिः सामान्या संसूच्यते। सुरक्षादृशा राज्ये अन्तर्जालसेवा अवरोधिता अस्ति। संसद भवन परिसरे वक्फ बोर्ड संशोधन विधेयकम् आलक्ष्य JPC इत्येतस्या मन्त्रणा समाचरिता। अत्र उपवेशने जमियत उलेमा हिंद इत्येतस्य प्रतिनिधयः निजपरामर्शान् प्रकाशितवन्तः। वरिष्ठः अधिवक्ता अश्विनी उपाध्यायः अपि वक्फ विधेयकम् अवलम्ब्य निजपरामर्शान् समितिसमक्षम् उपस्थापितवान्।
एतन्मध्ये एव तदा कोलाहलः समाचरितः यदा आरोपप्रत्यारोपक्रमे विपक्षिसांसदैः मन्त्रणायाः बहिष्कारः कृतः। सूत्रानुसारं कर्णाटकराज्ये अल्पसंख्यक आयोगस्य पूर्वाध्यक्षः अनवर मणिपाडी इत्येषः कर्णाटकराज्ये कांग्रेस शासनावधौ कांग्रेस दलाध्यक्षं मल्लिकार्जुन खड़गे इत्यमुं विरुध्य वक्फ सम्पत्तिगते प्रबन्धने गम्भीरम् आरोपं प्रकाशितवान्। सः उक्तवान् यत् वक्फ भूमि प्रशासनस्य अन्तर्गतं विशाल भूमि भ्रष्टाचारः जायमानः अस्ति। एतदर्थं प्राशासनिकाधिकारिणः राजनेतारः उत्तरदायिनः सन्ति। यद्यपि विपक्षि सांसदाः तदीयान् आरोपान् राजनीतिकरूपेण प्रेरितान् प्रतिपादितवन्तः, तावत् प्रकरणे अद्यापि मन्त्रणा प्रस्ताविता अस्ति। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः अद्य नवदिल्ल्यां 76तमं RRR इत्येतत् क्रमिकान् भारतीयारक्षिसेवायाः प्रशिक्षु अधिकारिणः सम्मिलेत् अथ वार्तां च कुर्यात्। अत्रावसरे संवादक्रमे प्रशिक्षु अधिकारिणः गृहमन्त्रिणः समक्षं स्वप्रशिक्षणगतान् अनुभवान् कथयेयुः। तत्रैव परिवीक्षाधीनाः अधिकारिणः देशस्य आन्तरिकसुरक्षासम्बद्धेषु समाह्वानविषयेषु गृहमन्त्रिणः मार्गदर्शनं प्राप्नुयुः। अल्जीरिया यात्रावधौ राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अल्जीरिया राष्ट्रपतिना अब्देल मजीद तेब्बौने इत्यनेन सह द्विपक्षीयां वार्ताम् अकरोत्। अत्रावसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अनतिचिरमेव राष्ट्रपतिरूपेण निर्वाचिताय अब्देल मजीद इत्येतस्मै शुभकामनाः प्रदत्तवती। उभाभ्यां राष्ट्राध्यक्षाभ्यां विभिन्नप्रकरणेषु चर्चा कृता अथ निवेशव्यापारयोः विशेषावधानपुरस्सरं भारत अल्जीरिया देशयोः सम्बन्धदृढीकरणाय सङ्कल्पितम्। राष्ट्रपतिवर्या तत्र अल्जीरिया देशे भारतपक्षतया निरन्तरं समर्थनाय आश्वस्तवती अथ अफ्रीका महाद्वीपं प्रति भारतीयां दृढां प्रतिबद्धतां पुष्टामपि कृतवती। भारत में से अल्जीरिया की पहली स्टेट विजिट पर आई हूँ। आज भारत अल्जीरिया संबंध के लिए एक ऐतिहासिक दिन है। मैं राष्ट्रपति तेवन को उनके हाल ही में पुनः निर्वाचित होने पर बधाई देती हूँ। न्यू अल्जीरिया का उनका दृष्टिकोण सराहनीय है। भारत और अल्जीरिया का कॉलोनियलिज्म के विरुद्ध संघर्ष का साझा इतिहास रहा है तथा हम अपने लोगों के लिए समृद्धि लाने की आकांक्षा में एकजुट है। आज मैंने राष्ट्रपति तेवन के साथ विभिन्न विषयों पर विचार विमर्श किया। मैंने राष्ट्रपति जी को भारत के निरंतर समर्थन का आश्वासन दिया। हम दोनों ने व्यापार और निवेश पर विशेष ध्यान देते हुए अपने संबंधों को और ऊंचे स्तर पर ले जाने का संकल्प लिया। लोकसभाध्यक्षः ओम बिड़ला इत्येषः स्विट्जरलैंड देशस्थे जेनेवा नगरे अन्तः संसदीय संघस्य 49अधिकैकशततमं सत्रं सम्बोधितवान्। अत्रान्तरे लोकसभाध्यक्षः शान्तिपूर्ण सतत भविष्यार्थं च विज्ञान प्रौद्योगिक्याः अथ नवाचारोपयोग विषये बलं प्रदत्तवान्। सममेव वैश्विक शान्ति समानता सतत विकासाय च विज्ञान प्रौद्योगिक्याः उपयोगः तेन आवश्यकः प्रतिपादितः। नवदिल्ल्यां गतदिने केन्द्रीय जलशक्तिमन्त्री CR पाटिलः पञ्चम राष्ट्रिय जलपुरस्कारस्य घोषणां कृतवान्। अक्टोबर मासस्य 22 दिनाङ्के विज्ञानभवने आयोजयिष्यमाणे कार्यक्रमे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः 9 श्रेण्यां 38 विजेतृभ्यः पुरस्कारान् प्रदास्यति। एतेषु श्रेष्ठराज्यश्रेण्याम् ओडिशा राज्येन प्रथमं स्थानं प्राप्तम्, उत्तरप्रदेशेन द्वितीयं स्थानं लब्धम् अथ गुजरात राज्यं समेत्य पुदुच्चेरीति प्रदेशेन अपि तृतीयं स्थानम् अर्जितमस्ति। अत्रान्तरे केन्द्रीय जलशक्तिमन्त्री कथितवान् यत् ग्रामीणस्थानेषु जलसंरक्षणदिशि उत्तमप्रयासाः विधीयमानाः सन्ति। राष्ट्रीय राजधान्यां दिल्ल्यां श्रीमाताजी निर्मलादेव्याः जन्मशताब्द समारोहे केन्द्रीयमन्त्रिणां
नितिन गडकरी इत्येतं समेत्य अनेके गणमान्याः उपस्थिताः अभवन्। अत्रावसरे केन्द्रीयमन्त्री नितिन गडकरी इत्यसौ मुद्राम् एकां प्रकाशितवान्। केन्द्रीयमन्त्री नितिन गडकरी इत्यसौ तत्र उक्तवान् यत् अस्माकं देशः अत्रत्यानां कला संस्कृतिरिक्थानां कारणेन विश्वस्मिन्नपि विश्वे आकर्षणकेन्द्रभूतम् अस्ति इति। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य द्विदिनात्मिकीं यात्राम् उद्दिश्य इस्लामाबादनगरं गच्छति, यत्र असौ SCO इति शंघाई सहयोग संघटनस्य उपवेशने सहभागितां समाचरिष्यति। इस्लामाबादनगरं प्राप्ते सति डॉक्टर जयशंकरः शंघाई सहयोग संघटनस्य सदस्यदेशानां स्वागतार्थं पाकिस्तान प्रधानमन्त्रिणा शहबाज शरीफ इत्येतेन आयोजयिष्यमाणे स्वागतभोजे सम्मिलितः स्यात्। प्रायः 9 वर्षानन्तरम् एषः प्रथमः अवसरः अस्ति यदा भारतस्य विदेशमन्त्री पाकिस्तानदेशस्य यात्रां करोति। एतन्निध्याय पाकिस्तानदेशस्य राजधान्यां पूर्णतया यातायातप्रतिबन्धः प्रवर्तयिष्यते। प्रकरणविशेषस्य अन्वीक्षणक्रमे भारतीय राजनैकाधिकारिणः विरुध्य कनाडा प्रशासनम् अनर्गलप्रयासान् कुरुते। प्रत्युत्तरे तावत् भारतदेशेन सबलम् उत्तरितमस्ति। राजनैकगतिरोधवर्धनकारणेन केनडादेशस्य 6 राजनैयिकाः भारतेन निष्कासिताः सन्ति। अक्टोबर् मासस्य 19 दिनाङ्कं यावत् ते भारतात् गच्छेयुः इति सूचना प्रकाशिता अस्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।